श्रीनागस्तोत्रम् अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान्
यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ
चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो
महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तुजैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तुजैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तुजैमिनिश्चैव पञ्चैते वज्रवारकाः मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डल अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः यत्राहिषायि भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा इति श्रीनागस्तोत्रम् सम्पूर्णम्।